रक्षित विरचितं महामहिमान्वितं आदित्यस्तोत्रं विस्तारायाममानं दशभिरुपगतो योजनानां सहस्रैः चक्रे पञ्चारनाभित्रितयवतिलसन्नेमिषट्के निविष्टः सप्तच्छन्दस्तुरङ्गहितवहनधुरोहायनां शत्रिवर्ग ह्यक्ताकप्ताखिलाङ्गः स्फुरतु मम पुरः स्यन्दनश्चान्दभानोः आदित्यैरप्सरोभिर्मुनिभिरहिवरैर्ग्रामणीयातु धानैः गन्धर्वैर्वाखिलैः परिवृतदशमांशस्य कृत्स्नं रथस्य मध्यं व्याप्याधितिष्ठन् मणिरिवनभसो मण्डलश्चण्डरश्मेः ब्रह्मज्योतिर्विवर्तः श्रुतिनिकरघनीभावरूपः समिन्धे निर्गच्छन्दोर्कबिम्बान् निखिलजनिभृतां हार्दनाडी प्रविष्टाः नाड्योवस्वादिबृन्दारकगणमधुनस्तस्य नानादिगुत्ताः वर्षन्तस्तोयमुष्टं तुहि नमहि जलान्यापि बन्तः समन्तात् पित्रादीनां स्वदौषध्यमृतरसकृतो भान्ति कान्ति प्ररोहाः श्रेष्ठांस्तेषां सहस्रे त्रिदिववसुधयोः पञ्चदिग्व्याप्तिभाजा शुभ्रांशं तारकौघं शशितनयमुखान् पञ्च चोद्भासयन्तः आरोहो भाजमुख्यास्त्रिभुवनदहने सप्त सूर्या भवन्तः सर्वान् व्याधीन् सुषुम्ना प्रभृतय इह मे सूर्यपादाः क्षिपन्तु आदित्यानाश्रिताः षण्णवतिगुणसहस्रान्विता रश्मयोन्ये मासे मासे विभक्तास्त्रिभुवनभवनं पावयन्तस्फुरन्ति येषां भुव्यप्रचारे जगदवनकृतां सप्तरश्म्युत्थितानां संसर्पे चाधिमासे व्रतयजनमुखाः सत्क्रियाः न क्रियन्ते आदित्यां मण्डलान्तः स्फुरदरुणवपुस्तेजसा व्याप्तविश्वं प्रातर्मध्याह्नसायं समयविभजनादृग्यजुस्सामसेव्यं प्राप्यं च प्रापकं च प्रथितमतिपथि ज्ञानिनामुत्तरश्मिन् साक्षाद् ब्रह्मेत्युपास्यम् सकलभयहराभ्युद्गमं संश्रयामि यच्छक्त्याधिष्ठितानां तपनहिमजलोत्सर्जनादिर्जगत्याम् आदित्यानामशेषः प्रभवति नियतः स्वस्वमासाधिकारः यत्प्राधान्यं व्यनक्ति स्वयमपि भगवान् द्वादशस्तेषु भूत्वा तं त्रैलोक्यस्य मूलं प्रणमत परमं दैवतं सप्तसप्तिं स्वः स्त्रीगन्धर्वयक्षा मुनिवरभुजगा यातु धानाश्च नित्यं नृत्यैर्गीतैरभीषु ग्रहनुतिवहनैरग्रतः सेवया च यस्य प्रीतिं वितन्वन्त्यमितपरिकरा द्वादश द्वादशैते हृद्याभिर्वालखिल्याः सरणिभणितिभिस्तं भजे लोकबन्धुं ब्रह्माण्डे यस्य जन्मोदितमुषसि
परब्रह्म मुख्यात्मजस्य ध्येयं रूपं शिरोदोश्चरणपदजुषा व्याहृतीनां त्रयेण तत्सत्यं ब्रह्म पश्याम्यहरहमभिदं नित्यमादित्यरूपं भूतानां भूनभत्स्वः प्रभृतिषु वसतां प्राणसूक्ष्मांशमेकम् आदित्ये लोकचक्षुष्य वहित मनसां योगिनां दृश्यमन्तः स्वच्छस्वर्णाभमूर्तिं विदलितनलिनोदारदृश्याक्षियुग्मं रुक्सामोद्गानगेष्णं निरतिशयलसल्लोककामेश भावम् सर्वावत्योदितत्वादुदितसमुदितं ब्रह्मशम्भुं प्रपद्ये ॐमित्युद्गीधभक्तेरवयवपदवीं प्राप्तवक्त्यर्क्षरेऽस्मिन् यस्योपास्तिः समस्तं दुरितमपनयत्वर्कबिम्बे स्थितस्य यत्पूजैकप्रधानान्यघमखिलमपि घ्नन्ति कृच्छ्रप्रतानि ध्यातः सर्वोपतापान् हरतु परशिवः सोऽयमाद्योऽभिषज्ञः आदित्ये मण्डलार्चिः पुरुषविभिदयाद्यन्तमध्यागमात्मा न्यागोपालाङ्गनाभ्यो नयनपथजुषा ज्योतिषादीप्यमानं गायत्रीमन्त्रसेव्यं निखिलजनधियां प्रेरकं विश्वरूपं नीलग्रीवं त्रिनेत्रं शिवमनिशमुमावल्लभं संश्रयामि अभ्राकल्पः शताङ्गः स्थिरपणितिमयं मण्डलं रश्मिभेदाः सहस्रास्तेषु सप्तश्रुतिभिरभिहिताः किञ्चिन्दूनाश्च लक्षाः एकैकेषां चतस्रस्तदनु दिनमणेरादिदेवस्य तिस्रः कप्ताः तत्तत्प्रभावप्रकटनमहिताः स्रग्धरा द्वादशैताः दुःस्वप्नं दुर्निमित्तं दुरितमखिलमप्यामयानप्यसाध्यान् दोषान् दुस्थानसंस्थग्रहगणजनितान् दुष्टभूतान् ग्रहादीन् निर्धूनोति स्थिरां च श्रियमिह लभते मुक्तिमभ्येति चान्ते सङ्कीर्त्य स्तोत्ररत्नं सकृदपि मनुजः प्रत्यहं प्रत्युरह्ना इति श्रीमदयपदीक्षितविरचित श्रीमदादित्यस्तोत्ररत्नं सम्पूर्णम्। अथ श्रीमदयपदीक्षितविरचितं महामहिमान्वितं आदित्यस्तोत्रम् विस्तारायाममानं दशभिरुपगतो योजनानां सहस्रैः चक्रे पञ्चारनाभित्रितयवतिलसन्नेमिषट्के निविष्टः सप्तच्छन्दस्तुरङ्गहितवहनधुरोहायनां शत्रिवर्ग ह्यक्ताकप्ताखिलाङ्गः स्फुरतु मम पुरः स्यन्दनश्चान्दभानोः आदित्यैरप्सरोभिर्मुनिभिरहिवरैर्ग्रामणीयातु धानैः गन्धर्वैर्वाखिलैः परिवृतदशमांशस्य कृत्स्नं रथस्य मध्यं व्याप्याधितिष्ठन् मणिरिवनभसो मण्डलश्चण्डरश्मेः ब्रह्मज्योतिर्विवर्तः श्रुतिनिकरघनीभावरूपः समिन्धे निर्गच्छन्दोर्कबिम्बान्
निखिलजनिभृतां हार्दनाडी प्रविष्टाः नाड्यो वस्वादिबृन्दारकगणमधुनस्तस्य नानादिगुत्ताः वर्षन्तस्तोयमुष्टं तुहि नमहि जलान्यापि बन्तः समन्तात् पित्रादीनां स्वदौषध्यमृतरसकृतो भान्ति कान्ति प्ररोहाः श्रेष्ठांस्तेषां सहस्रे त्रिदिव वसुधयोः पञ्चदिग्व्याप्तिभाजा शुभ्रांशुं तारकौघं शशितनयमुखान् पञ्च चोद्भासयन्तः आरोहो भाजमुख्यास्त्रिभुवनदहने सप्त सूर्या भवन्तः सर्वान् व्याधीन् सुषुम्ना प्रभृतय इह मे सूर्यपादाः क्षिपन्तु आदित्यानाश्रिताः षण्णवतिगुणसहस्रान्विता रश्मयोन्ये मासे मासे विभक्तास्त्रिभुवनभवनं पावयन्तः स्फुरन्ति येषां भुव्यप्रचारे जगदवनकृतां सप्तरश्म्युत्थितानां संसर्पे चाधिमासे व्रतयजनमुखाः सत्क्रियाः न क्रियन्ते आदित्यां मण्डलान्तः स्फुरदरुणवपुस्तेजसा व्याप्तविश्वं प्रातर्मध्याह्नसायं समयविभजनादृग्यजुस्सामसेव्यं प्राप्यं च प्रापकं च प्रथितमतिपथि ज्ञानिनामुत्तरश्मिन् साक्षाद् ब्रह्मेत्युपास्यम् सकलभयहराभ्युद्गमं संश्रयामि यच्छक्त्याधिष्ठितानां तपनहिमजलोत्सज्जनादिर्जगत्याम् आदित्यानामशेषः प्रभवति नियतः स्वस्वमासाधिकारः यत्प्राधान्यं व्यनक्ति स्वयमपि भगवान् द्वादशस्तेषु भूत्वा तं त्रैलोक्यस्य मूलं प्रणमत परमं दैवतं सप्तसप्तिम् स्वस्त्रीगन्धर्वयक्षा मुनिवरभुजगा यातुधानाश्च नित्यम् नृत्यैर्गीतैरभीषु ग्रहनुतिवहनैरग्रतः सेवया च यस्य प्रीतिं वितन्वन्त्यमितपरिकरा द्वादश द्वादशैते हृद्याभिर्वालखिल्याः सरणिभणितिभिस्तं भजे लोकबन्धुम् ब्रह्माण्डे यस्य जन्मोदितमुषसी परब्रह्ममुख्यात्मजस्य ध्येयं रूपं शिरोदोश्चरणपदजुषा व्याहृतीनां त्रयेण तत्सत्यं ब्रह्म पश्याम्यहरहमभिदं नित्यमादित्यरूपं भूतानां भूनभत्स्वः प्रभृतिषु वसतां प्राणसूक्ष्मांशमेकम् आदित्ये लोकचक्षुष्यवहितमनसां योगिनां दृश्यमन्तः स्वच्छस्वर्णाभमूर्तिं विदलितनलिनोदारदृश्याक्षियुग्मं रुक्सामोद्गानगेष्णं निरतिशयलसल्लोककामेशभावम् सर्वावत्योदितत्वादुदितसमुदितं ब्रह्मशम्भुं प्रपद्ये ॐमित्युद्गीधभक्तेरवयवपदवीं प्राप्तवक्त्यर्क्षरेऽस्मिन् यस्योपास्तिः समस्तं
दुरितमपनयत्वर्गबिम्बे स्थितस्य यत्पूजैकप्रधानान्यघमखिलमपि घ्नन्ति कृच्छ्रप्रतानि ध्यातः सर्वोपतापान् हरतु परशिवः सोऽयमाद्योऽभिषज्ञः आदित्ये मण्डलार्चिः पुरुषविभिदयाद्यन्तमध्यागमात्मा न्यागोपालाङ्गनाभ्यो नयनपथजुषा ज्योतिषादीप्यमानम् गायत्रीमन्त्रसेव्यम् निखिलजनधियां प्रेरकं विश्वरूपं नीलग्रीवं त्रिनेत्रं शिवमनिशमुमावल्लभं संश्रयामि अभ्राकल्पः शताङ्गः स्थिरपणितिमयं मण्डलं रश्मिभेदाः साहस्रास्तेषु सप्तश्रुतिभिरभिहिताः किञ्चिन्दूनाश्च लक्षाः एकैकेषां चतस्रस्तदनु दिनमणेरादिदेवस्य तिस्रः कप्ताः तत्तत्प्रभावप्रकटनमहिताः स्रग्धरा द्वादशयिताः दुःस्वप्नं दुर्निमित्तं दुरितमखिलमप्यामयानप्यसाध्यान् दोषान् दुस्थानसंस्थग्रहगणजनितान् दुष्टभूतान् ग्रहादीन् निर्धूनोति स्थिरां च श्रियमिह लभते मुक्तिमभ्येति चान्ते सङ्कीर्त्य स्तोत्ररत्नं सकृदपि मनुजः प्रत्यहं प्रत्युरह्ना इति श्रीमदयप्पदीक्षितविरचित श्रीमदादित्यस्तोत्ररत्नं सम्पूर्णम्। अथ श्रीमदयप्पदीक्षितविरचितं महामहिमान्वितम् आदित्यस्तोत्रम् विस्तारायाममानं दशभिरुपगतो योजनानां सहस्रैः चक्रे पञ्चारनाभित्रितयवतिलसन्नेमि षट्के निविष्टः सप्तच्छन्दस्तुरङ्गहितवहनधुरोहायनां शत्रिवर्ग ह्यक्ताकप्ताखिलाङ्गः स्फुरतु मम पुरः स्यन्दनश्चान्दभानोः आदित्यैरप्सरोभिर्मुनिभिरहिवरैर्ग्रामणीयातु धानैः गन्धर्वैर्वाखिलैः परिवृतदशमांशस्य कृत्स्नं रथस्य मध्यं व्याप्याधितिष्ठन् मणिरिवनभसो मण्डलश्चण्डरश्मेः ब्रह्मज्योतिर्विवर्तः श्रुतिनिकरघनीभावरूपः समिन्धे निर्गच्छन्दोर्कबिम्बान् निखिलजनिभृतां हार्दनाडी प्रविष्टाः नाड्योऽवस्वादिबृन्दारकगणमधुनस्तस्य नानादिगुत्ताः वर्षन्तस्तोयमुष्टं तुहिनमहि जलान्यापिबन्तः समन्तात् पित्रादीनां स्वदौषध्यमृतरसकृतो भान्ति कान्तिप्ररोहाः श्रेष्ठांस्तेषां सहस्रे त्रिदिववसुधयोः पञ्चदिग्व्याप्तिभाजा शुभ्रांशं तारकौघं शशितनयमुखान् पञ्च चोद्भासयन्तः आरोहो भाजमुख्यास्त्रिभुवनदहने सप्तसूर्या भवन्तः सर्वान् व्याधीन् सुषुम्ना प्रभृतय इह मे सूर्यपादाः क्षिपन्तु आदित्यानाश्रिताः षण्णवतिगुणसहस्रान्विता रश्मयोऽन्ये
मासे मासे विभक्ता त्रिभुवन भवनं पावयन्तस्पुरन्ति येषां भुव्यप्रचारे जगदवनकृतां सप्तरश्म्युत्थितानां संसर्पे चाधिमासे व्रतयजनमुखाः सत्क्रियाः न क्रियन्ते आदित्यां मण्डलान्तः स्फुरदरुणवपुस्तेजसा व्याप्तविश्वं प्रातर्मध्याह्नसायं समयविभजनाद्रुग्यजुस्सामसेव्यं प्राप्यं च प्रापकं च प्रथितमतिपथि ज्ञानिनामुत्तरश्मिन् साक्षाद् ब्रह्मेत्युपास्यम् सकलभयहराभ्युद्गमं संश्रयामि यच्छक्त्याधिष्ठितानां तपनहिमजलोत्सज्जनादिर्जगत्याम् आदित्यानामशेषः प्रभवति नियतः स्वस्वमासाधिकारः यत्प्राधान्यं व्यनक्ति स्वयमपि भगवान् द्वादशस्तेषु भूत्वा तं त्रैलोक्यस्य मूलं प्रणमत परमं दैवतं सप्तसप्तिम् स्वस्त्रीगन्धर्वयक्षा मुनिवरभुजगा यातुधानाश्च नित्यम् नृत्यैर्गीतैरभीषु ग्रहनुतिवहनैरग्रतः सेवया च यस्य प्रीतिं वितन्वन्त्यमितपरिकरा द्वादश द्वादशैते हृद्याभिर्वालखिल्याः सरणिभणितिभिस्तं भजे लोकबन्धुं ब्रह्माण्डे यस्य जन्मोदितमुषसि परब्रह्ममुख्यात्मजस्य ध्येयं रूपं शिरोदोश्चरणपदजुषा व्याहृतीनां त्रयेण तत्सत्यं ब्रह्म पश्याम्यहरहमभिदं नित्यमादित्यरूपं भूतानां भूनभत्स्वः प्रभृतिषु वसतां प्राणसूक्ष्मांशमेकम् आदित्ये लोकचक्षुष्य वहितमनसां योगिनां दृश्यमन्तः स्वच्छस्वर्णाभमूर्तिं विदलितनलिनोदारदृश्याक्षियुग्मं रुक्सामोद्गानगेष्णं निरतिशयलसल्लोककामेशभावम् सर्वावत्योदितत्वादुदितसमुदितं ब्रह्मशम्भुं प्रपद्ये ॐमित्युद्गीधभक्तेरवयवपदवीं प्राप्तवक्त्यर्क्षरेऽस्मिन् यस्योपास्तिः समस्तं दुरितमपनयत्वर्कबिम्बे स्थितस्य यत्पूजैकप्रधानान्यघमखिलमपि घ्नन्ति कृच्छ्रप्रतानि ध्यातः सर्वोपतापान् हरतु परशिवः सोऽयमाद्योऽभिषज्ञः आदित्ये मण्डलार्चिः पुरुषविभिदयाद्यन्तमध्यागमात्मा न्यागोपालाङ्गनाभ्यो नयनपथजुषा ज्योतिषादीप्यमानं गायत्रीमन्त्रसेव्यं निखिलजनधियां प्रेरकं विश्वरूपं नीलग्रीवं त्रिनेत्रं शिवमनिशमुमावल्लभं संश्रयामि अभ्राकल्पः शताङ्गः स्थिरपणितिमयं मण्डलं रश्मिभेदाः सहस्रास्तेषु सप्तश्रुतिभिरभिहिताः किञ्चिन्दूनाश्च लक्षाः एकैकेषां चतस्रस्तदनु
दीनमणेरादिदेवस्य तिस्रः कप्ताः तत्तत्प्रभावप्रकटनमहिताः स्रग्धरा द्वादशैताः दुःस्वप्नं दुर्निमित्तं दुरितमखिलमप्यामयानप्यसाध्यान् दोषान् दुस्थान संस्थग्रहगणजनितान् दुष्टभूतान् ग्रहादीन् निर्धूनोति स्थिरां च श्रियमिह लभते मुक्तिमप्येति चान्ते संकीर्त्य स्तोत्ररत्नं सकृदपि मनुजः प्रत्यहं प्रत्युरह्ना इति श्रीमदयपदीक्षितविरचित श्रीमदादित्यस्तोत्ररत्नं सम्पूर्णम्। अथ श्रीमदयपदीक्षितविरचितं महामहिमान्वितं आदित्यस्तोत्रम् विस्तारायाममानं दशभिरुपगतो योजनानां सहस्रैः चक्रे पञ्चारनाभित्रितयवतिलसन्नेमिषट्के निविष्टः सप्तच्छन्दस्तुरङ्गहितवहनधुरोहायनां शत्रिवर्ग ह्यक्ताकप्ताखिलाङ्गः स्फुरतु मम पुरः स्यन्दनश्चान्दभानोः आदित्यैरप्सरोभिर्मुनिभिरहिवरैर्ग्रामणीयातु धानैः गन्धर्वैर्वाखिलैः परिवृतदशमांशस्य कृत्स्नं रथस्य मध्यं व्याप्याधितिष्ठन् मणिरिवनभसो मण्डलश्चण्डरश्मेः ब्रह्मज्योतिर्विवर्तः श्रुतिनिकरघनीभावरूपः समिन्धे निर्गच्छन्दोर्कबिम्बान् निखिलजनिभृतां हार्दनाडी प्रविष्टाः नाड्यो वस्वादिबृन्दारकगणमधुनस्तस्य नानादिगुत्ताः वर्षन्तस्तोयमुष्टं तु हि न महि जलान्यापि बन्तः समन्तात् पित्रादीनां स्वदौषध्यमृतरसकृतो भान्ति कान्ति प्ररोहाः श्रेष्ठांस्तेषां सहस्रे त्रिदिव वसुधयोः पञ्चदिग्व्याप्तिभाजा शुभ्रांशं तारकौघं शशितनयमुखान् पञ्च चोद्भासयन्तः आरोहो भाजमुख्यास्त्रिभुवनदहने सप्त सूर्या भवन्तः सर्वान् व्याधीन् सुषुम्ना प्रभृतय इह मे सूर्यपादाः क्षिपन्तु आदित्यानाश्रिताः षण्णवतिगुणसहस्रान्विता रश्मयोन्ये मासे मासे विभक्तास्त्रिभुवनभवनं पावयन्तस्फुरन्ति येषां भुव्यप्रचारे जगदवनकृतां सप्तरश्म्युत्थितानां संसर्पे चाधिमासे व्रतयजनमुखाः सत्क्रियाः न क्रियन्ते आदित्यां मण्डलान्तः स्फुरदरुणवपुस्तेजसा व्याप्तविश्वं प्रातर्मध्याह्नसायं समयविभजनादृग्यजुस्सामसेव्यं प्राप्यं च प्रापकं च प्रथितमतिपथिज्ञानिनामुत्तरश्मिन् साक्षाद् ब्रह्मेत्युपास्यम् सकलभयहराभ्युद्गमं संश्रयामि यच्छक्त्याधिष्ठितानां तपनहिमजलोत्सर्जनादिर्जगत्यां
आदित्यानामशेषः प्रभवति नियतः स्वस्वमासाधिकारः यत्प्राधान्यं व्यनक्ति स्वयमपि भगवान् द्वादशस्तेषु भूत्वा तं त्रैलोक्यस्य मूलं प्रणमत परमं दैवतं सप्तसप्तिम् स्वस्त्रीगन्धर्वयक्षा मुनिवरभुजगा यातुधानाश्च नित्यं नृत्यैर्गीतैरभीषु ग्रहनुतिवहनैरग्रतः सेवया च यस्य प्रीतिं वितन्वन्त्यमितपरिकरा द्वादश द्वादशैते हृद्याभिर्वालखिल्याः सरणिभणितिभिस्तं भजे लोकबन्धुं ब्रह्माण्डे यस्य जन्मोदितमुषसि परब्रह्ममुख्यात्मजस्य ध्येयं रूपं शिरोदोश्चरणपदजुषा व्याहृतीनां त्रयेण तत्सत्यं ब्रह्म पश्याम्यहरहमभिदं नित्यमादित्यरूपम् भूतानां भूनभत्स्वः प्रभृतिषु वसतां प्राणसूक्ष्मांशमेकम् आदित्ये लोकचक्षुष्यवहितमनसां योगिनां दृश्यमन्तः स्वच्छस्वर्णाभमूर्तिं विदलितनलिनोदारदृश्याक्षियुग्मम् रुक्सामोद्गानगेष्णं निरतिशयलसल्लोककामेश भावं सर्वावत्योदितत्वादुदितसमुदितं ब्रह्मशम्भुं प्रपद्ये ॐमित्युद्गीधभक्तेरवयवपदवीं प्राप्तवक्त्यर्क्षरेऽस्मिन् यस्योपास्तिः समस्तम् दुरितमपनयत्वर्कबिम्बे स्थितस्य यत्पूजैकप्रधानान्यघमखिलमपि घ्नन्ति कृच्छ्रप्रतानि ध्यातः सर्वोपतापान् हरतु परशिवः सोऽयमाद्योऽभिषज्ञः आदित्ये मण्डलार्चिः पुरुषविभिदयाद्यन्तमध्यागमात्मा न्यागोपालाङ्गनाभ्यो नयनपथजुषा ज्योतिषादीप्यमानम् गायत्रीमन्त्रसेव्यं निखिलजनधियां प्रेरकं विश्वरूपं नीलग्रीवं त्रिनेत्रं शिवमनिशमुमावल्लभं संश्रयामि अभ्राकल्पः शताङ्गः स्थिरपणितिमयं मण्डलं रश्मिभेदाः सहस्रास्तेषु सप्तश्रुतिभिरभिहिताः किञ्चिन्दूनाश्च लक्षाः एकैकेषां चतस्रस्तदनु दिनमणेरादिदेवस्य तिस्रः कप्ताः तत्तत्प्रभावप्रकटनमहिताः स्रग्धरा द्वादशैताः दुःस्वप्नं दुर्निमित्तं दुरितमखिलमप्यामयानप्यसाध्यान् दोषान् दुस्थानसंस्थग्रहगणजनितान् दुष्टभूतान् ग्रहादीन् निर्धूनोति स्थिरां च श्रियमिह लभते मुक्तिमभ्येति चान्ते सङ्कीर्त्य स्तोत्ररत्नं सकृदपि मनुजः प्रत्यहं प्रत्युरह्ना इति श्रीमदयप्पदीक्षितविरचित श्रीमदादित्यस्तोत्ररत्नं सम्पूर्णम्।